सर्वस्य सिद्धे सर्वमेव तेनाप्नोति सर्वं जयते शतं जीवजगतो वर्तमानं नित्यनिगमो भवति शतं दीर्घमायुर्वर्धयेनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुर्धा अग्रे हविषो दिशानो घृतः प्रतीको घृतयो निरेति घृतं पेत्वा मधुसारगव्यम् इत्येव पुत्रमभिरक्षतातिमम् ॐ औषधयः संवदन्ति सोमेन सह राज्ञा स्मै करोति ब्राह्मणस्त्वगं राजन् पारयामसि पारयामसि इति पारयामसि ॐ शतमानं भवति शताय पुरुषस्य देन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति श्रीर्वर्चस्वमायुष्यमारोग्यमाविधा शोभमानं महीयते धान्यं धनं पुत्रलाभं शतसंवत्सरं दीर्घमायुष्यभवो